தேவி நாராயணியம் தசகம் 36 மூல பிரகிருதி மகிமா. त्वमेव मूल प्रकृतिस्त्वमात्मा त्वमस्य रूपा बहुरूपिणी च दुर्गा च राधा कमला च सावित्री आख्या सरस्वत्यपि च त्वमेव दुर्गा जगद्दुर्गतिनाशिनी त्वं श्रीकृष्णलीला रसिकासि राधा शोभा स्वरूपासि गृकादिषु श्रीः विद्या स्वरूपासि सरस्वती च सरस्वतीः गुरुशापनष्टां त्वं याज्ञवल्क्याय ददात विद्यां त्वामेव वाणी कवचं जपन्तः प्रसाद्य विद्यां बहवोऽधि जग्मुः त्वं देवि सावित्र्यभिधां ददासि प्रसादतस्ते खलु वेदमातुः लेभे नृपालोष्वपतिस्तनूजां नाम्ना च सावित्र्य भवत्किलैषा सा सत्यवन्तं मृतमात्मकान्तम् आजीवयन्ती श्वशुरं विदाय दूरीकृतान्त्यं तनयानसूत यमाद्गुरोराप च धर्मशास्त्रम् स्कन्दस्य पत्नी खलु बालकाधिष्ठात्री च षष्ठीति जगत्प्रसिद्धा त्वं देवसेना धनदादनानाम् अपुत्रिणां पुत्रसुखं ददासि सत्कर्मलब्धे तनये मृते तु प्रियव्रतो दूयत भक्तवर्यः तं जीवयित्वा मृतमस्य दत्त्वा स्वभक्तवात्सल्यमदर्शयस्त्वं त्वमेव गंगा तुलसीधरा च स्वाहा स्वदा त्वं सुरभिश्च देवी त्वं दक्षिणा कृष्णमयी च राधा ददासि राधामय कृष्णतां च त्वं ग्रामदेवी नगरादिदेवी वनादिदेवी गृहदेवता च सम्पूज्यते भक्तजनैश्चयाया सा त्वमेवासि महानुभावी यद्यत् श्रुतं दृष्टमपि स्मृतं च तत्तत्त्वदीयं हि कलांशजालं न किञ्चनास्त्येव शिवे त्वदन्यत् भूयोऽपि मूलप्रकृते नमस्ते. ஓம் ஸ்ரீமாத்ரே நமக. ஓம் ஸ்ரீமாத்ரே நமக. ஓம் ஸ்ரீமாத்ரே நமக. தசகம் 37 விஷ்ணு மகத்வம். पुरा हरिस्त्वां किल सात्विकेन प्रसादयामास मखेन देवी सुरेषु तं श्रेष्ठतमं चकर्त सतेन सर्वत्र बभूव पूज्यः अधर्मवृद्धिश्च यदा त्रिलोके धर्मक्षयश्चापि तदा भवत्या धर्मं समुद्धर्तुम् अधर्मं वृद्धं माष्टुञ्च देव्येष नियुज्यते हि सईड्यते सर्वत एव सर्वैः पत्न्या च भूतैश्च समं गिरीशः इळावृते पुरुष सन्निधाने संकर्षणाख्यं भजते मुरारिं तमेव भद्रश्रवसो हयास्यं भद्राश्ववर्षे मुनयस्तुवन्ति प्रह्लाद उच्चैर्हरिवर्षवासी विश्वातिशान्त्यै नृहरिं च नौति श्रीकेतुमाले खलु कामरूपं तं रम्यके मत्स्य तनुं मनुश्च हिरण्मये कूर्म शरीरभाजं स्तुवन्ति नारायणमर्यमा च महावराहं कुरुषूतरेषु भूरागवं किं पुरुषे हनुमान् तं नारदो भारतवर्षवर्ती नरं च नारायणमाश्रयन्ते सत्कर्म भूमिर्भरतस्य राज्यं सन्त्यत्र वैकुण्ठकतैकसक्ताः तीर्थानि पुण्याश्रमपर्वताश्च जन्मात्र देवा स्पृहयन्त्यजस्रं प्रह्लादपौत्र सुतलादिवासः सुरक्षितश्चात्मनिवेदनेन वार्धक्यरोगक्लमभीतिमुक्तो महाबलिर्वामनमेव नौति सहस्रशीर्षशिरसा ददक्ष्मां हलिहरेस्ताम् असमूर्तिरार्यैः संस्तूयमानः सहनागकन्यः पातालमूले च सलीलमास्ते विचित्ररूपं जगतां हिताय सर्वे स्तुवन्त्यच्युतमिद्धभक्त्या येनं कुरुत्वं वरदानदक्षं मातः कृपार्द्रे वरदे नमस्ते. ஓம் ஸ்ரீமாத்ரே நமக. ஓம் ஸ்ரீமாத்ரே நமக. ஓம் ஸ்ரீமாத்ரே நமக. தசகம் 38 சித்த சுத்தி பிராதான்யம். अंतर्मुखो यस्वशुभे चैव स्वयं विमर्शेन मनोमलानि दृष्ट्वा शमाद्यै दुनुते समूलं सभाग्यवान् देवि तव प्रियश्च न वेदशास्त्राध्ययनेन तीर्थ संसेवया दान तपोव्रतैर्वा शुद्धिं मनो याति तव स्मृतेस्तद् वैषद्यमादर्श वदेति मातः शुद्धिर्न यज्ञेन यजन् शशाङ्कः पत्नीं गुरोः प्राप भृशं स्मरार्थः
शतक्रतुर्गौतमधर्मपत्नीम् अगाधकल्यां मदनेषु विद्धः सविघ्नकारी तपसा मुनीनां गतस्पृहं योगिवरं प्रशान्तं हा विश्वरूपं पविना जगान न किञ्चन कार्यमधर्मबुद्धेः मुनिर्वसिष्ठः खलु तीर्थसेवी तपो निदीर्घादिसुतश्च कोपात् उभौ मितशेपतुराडिभावं प्राप्तः किलैको बकतां परश्च धनानि पृष्टानि गुरून् दातॄन् स्वान् भार्गवान् पुत्र कळत्र भाजक क्रुद्धः परं हैहय भूमिपालाः न्यपीडयन् कोत्र विशुद्धचित्तः कुर्यान्न किं लोभहतो मनुष्यो युधिष्ठिराद्या अपि धर्मनिष्ठाः पितामहं बन्धुजनान् गुरुंश्च रणे निजग्नुः खलु राज्यलोभात् कृष्णोपदिष्टो जनमेजयस्तु शुद्धान्तरङ्गः पितरं मखेन परीक्षितं पापविमुक्तमार्यं विधायते प्रापयति स्म लोकं सदा सदाचाररतो विविक्ते देशे निषण्णश्चरणाम्बुजैते ध्यायन्नजस्रं निजवासनायो निमाष्टिसत्त्वन्मयताम् उपैति ज्ञानं न भक्तिर्न तपो न योग बुद्धिर्न मे चित्तजयोऽपि मातः अन्धं तमोहं प्रविशामि मृत्योः समुद्धरेमं वरदे नमस्ते ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः दशकं 39 मणिद्वीप निवासिनी सुधा समुद्रो जगतां त्रयाणां छत्री भवन् मञ्जुतरङ्गफेनक सवालुका शङ्ख विचित्ररत्नक सतारकव्यो मसमो विभाति तन्मध्य देशे विमलं मणिद्वीप आख्यं पदं देवि विराजते ते यदुच्यते संसृतिनाशकारी सर्वोत्तरं पावन पावनं च तत्रास्त्ययो धातुमयो मनोज्ञः सालो मकासारमयस्ततश्च एवञ्च ताम्रादिमया किलाष्टाः दशातिचित्रा वर्णा लसन्ति तैरावृतन्ते पदमद्वितीयं विभाति चिन्तामणि सद्मदेवी सन्त्यत्र सत्स्तम्भ सहस्ररम्य शृङ्गारमुक्त्यादिकमण्डपाश्च ब्रह्माण्डकोटिः सुखमावसन्त उपासकास्ते मनुजासुराश्च दैत्याश्च सिद्धाश्च ततेतरे च यदन्ततो यान्ति पदं तदेतत् त्वं मण्डपस्था बहुशक्तियुक्ता शृणोषि देवी कळगीतकानि ज्ञानं विमुक्तिं च ददासि लोक रक्षामजस्रं कुरुषे च देवी मञ्चोऽस्ति चिन्तामणिगेहतस्ते ब्रह्मा हरिरुद्र इहेश्वरश्च खुरा भवन्त्यस्य सदाशिवस्तु विराजते सत्फलकत्वमाप्तः तस्योपरि श्रीभुवनेश्वरित्वं सर्वेश वामाङ्कतले निषण्णा चतुर्भुजा भूषणभूषिताङ्गी निर्व्याजकारुण्यवती विभासि प्रतिक्षणं कारयसि त्वमिच्छा ज्ञानक्रियाशक्तिसमन्वितात्र त्रिमूर्तिभिः शक्तिसहस्रयुक्ता ब्रह्माण्डसर्गस्थितिसंहृतिश्च सा त्वं हि वाचां मनसोऽप्यगम्या विचित्ररूपासि सदाप्यरूपा पुरः सतां सन्निहिता कृपार्द्रा सदा मणिद्वीपनिवासिनी च सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं मातर्मदन्तकरणे निषण्णा विद्यामयं मां कुरु बन्धमुक्तं बन्धं च मोक्षं च ददास्य सक्ता दासोऽस्मि ते देवि नमो नमस्ते ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः दशकं 40 प्रार्थना आद्येति विद्येति च कथ्यते या चोदयेत् बुद्धिमुपासकस्य ध्यायामि तामेव सदापि सर्वचैतन्यरूपां भवमोचनीं त्वां सर्वचैतन्यरूपां ताम् आद्यां विद्यां च धीमहि बुद्धिं यो नः प्रचोदयात् प्रतिष्ठितान्तःकरणेस्तु वाङ्मे वदामि सत्यं न वदाम्यसत्यं सत्योक्तिरेनं परिपातु मां मे श्रुतं च मा विस्मृतिमेतु मातः
तेजस्वि मेदितम् अजस्रमस्तु मामा परद्वेषमतिश्च देवी करोमि वीर्याणि समं सुहृद्भिः विद्या परा सावतु मां प्रमादात् त्वं रक्ष मे प्राणशरीरकर्म ज्ञानेन्द्रियान्तःकरणानि देवी भवन्तु धर्मामयि वैदिकास्ति निराकृतिर्मास्तु मितः कृपार्द्रे यत् श्रूयते यत् खलु दृश्यते च तदस्तु भद्रं सकलं यजत्रे त्वां संस्तुवन् अस्तसमस्तरोग आयुष्शिवे देवहितं नयानि अविघ्नमायात्विह विश्वतो मे ज्ञानं प्रसन्ना मम बुद्धिरस्तु नावेव सिन्धुं दुरितं समस्तं त्वत्सेवयैवातितरामि देवी उर्वारुकं बन्धनतो यथैव तथैव मुच्येय च कर्मपाशात् त्वां त्र्यम्बकां कीर्तिमतीं यजेयः सन्मार्गतो मां नय विश्वमातः क्षीणायुषो मृत्युगतान् स्वशक्त्या दीर्घायुषो वीतभयान् करोषि सङ्गच्छतः संवदतश्च सर्वान् परोपकारैकरतान् कुरुष्व मर्त्यो ह्यहं बालिश बुद्धिरेव धर्मान् अभिज्ञोऽप्यपराधकृच्च दुर्लभं मे कपिहस्तपुष्प सुमाल्यवत्शीर्णमिदं नृजन्म यथा पथा वारि यथा च गौस्वं वत्सं तथा धावतु मां मनस्ते विश्वानि पापानि विनाश्य मे यत् भद्रं शिवे देहि तदार्तिहन्त्री बहुक्तिभिः किं विदितस्त्वयाहं पुत्रः शिशुस्ते न च वेद्मि किञ्चित् आगच्छ पश्यामि मुखारविन्दं पदाम्बुजाभ्यां सततं नमस्ते ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 41 प्रणामम् देवि त्वदावास्यम् इदं न किञ्चिन् वस्तु त्वदन्यद् बहुदेव भासि देवासुरासृक्पणरादिरूपा विश्वात्मिके ते सततं नमोऽस्तु न जन्मते कर्म च देवि लोकक्षेमाय जन्मानि ददासि मातः करोषि कर्माणि च निःस्पृहा त्वं जगद्विधात्रै सततं नमस्ते तत्त्वत्पदं यद् ध्रुवमारुरुक्षुः पुमान् व्रती निश्चलदेहचित्तः करोति तीव्राणि तपांसि योगी तस्यै नमस्ते जगदम्बिकायै त्वदाज्ञया वात्यनिलो नलश्च ज्वलत्युदेति द्रुमणिः शशी च निजैर्निजैः कर्मभिरेव सर्वे त्वां पूजयन्ते वरदे नमस्ते भक्तिर्न वन्द्या यत एव देवी रागादिरोगाभिभवात् विमुक्ताः मत्यादयस्त्वत्पदमाप्नुवन्ति तस्यै नमस्ते भुवनेशि मातः सर्वात्मना यो भजते त्वदङ्घ्रिं माया तवामुष्य सुखं ददाति दुःखं च सा त्वद्विमुखस्य देवी मायाधिनाते सततं नमस्ते दुःखं न सुखं सुखं च त्वद्विस्मृते दुःखमसह्य भारं सुखं सदा त्वत्स्मरणं महीषि लोकायशं देहि नमो नमस्ते पतन्तु ते देवि कृपा कटाक्षाः सर्वत्र भद्राणि भवन्तु नित्यं सर्वोऽपि मृत्योरमृतत्वमेतु नश्यन्त्वभद्राणि शिवे नमस्ते नमो नमस्तेऽखिलशक्तियुक्ते नमो नमस्ते जगतां विधात्री नमो नमस्ते करुणार्द्रचित्ते नमो नमस्ते सकलातिहन्त्री दुर्गे महालक्ष्मि नमो नमस्ते भद्रे महावाणि नमो नमस्ते कल्याणि मातङ्गी रमे भवानी सर्वस्वरूपे सततं नमस्ते यत्किञ्चिदज्ञातवतेह देवी नारायणीयं रचितं मयेदम् अभद्रनाशाय सतां हिताय तव प्रसादाय च नित्यमस्तु यत्किञ्चिदज्ञातवतेह देवी नारायणीयं रचितं मयेदम् अभद्रनाशाय सतां हिताय तव प्रसादाय च नित्यमस्तु कायेन वाचा मनसेन्द्रियैर्वा मा जातु पापं करवाणि देवी ममास्तु सत्कर्म रतिप्रियस्ते भवानि भक्तं कुरु मां नमस्ते
यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवि नारायणि नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरि। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरि। ॐ श्रीजगदम्बार्पणमस्तु।